श्रीशिवाभिषेकमन्त्राः अभिषेक पयः पृथिव्यां पय ओखधिको पयो दिव्यन्तरिक्षे पयो धाः पयस्वतिः प्रदिशः सन्तो मह्यां मा कामधेनुसमुद्भूतं सर्वेषां जीवनं परम् पावनं यज्ञहेतुश्च पयः स्नानाय गृह्यतां भगवते सदा शिवाय नमः पयः स्नानं समर्पयामि पयः स्नानान्ते शुद्धोदकस्नानं समर्पयामि शुद्धोदकस्नानान्ते आचमनीयं जलं समर्पयामि ॐ दधिक्राब्णो अकारिखं जिष्णोरस्वस्य वाजिनः सुरभिनो मुखा करत्प्रण आयुगुं खितारिखत पयसस्तु समुद्भूतं मधुराम्लं शशिप्रभं दध्यानी तं मया देव स्नानार्थं प्रतिगृह्यताम् भगवते श्रीसाम्ब सदाशिवाय नमः दधिस्नानं समर्पयामि शुद्धोदक शुद्धोदकस्नानं समर्पयामि शुद्धोदकस्नानान्ते आचमनीयं जलं समर्पयामि ॐ घृतं मेमिक्षे घृतमस्य जो निर्घृते श्रेतो घृतं वस्य धाम अनुख्वधमा वह मादयस्व स्वाहा क्रतं वृक्षभवक्षि हव्यां मा नवनीतसमुत्पन्नं सर्वसन्तोषकारकं घृतं तुभ्यं प्रदास्यामि स्नानार्थं प्रतिगृह्यतां भगवते श्रीसाम्ब सदाशिवाय नमः घृतस्नानं समर्पयामि घृतस्ना शुद्धोदक समर्पया शुद्धोदक आचमनीय जलम सर्पयामी ओं मधुवाता मधुशर ते सिंधव मधुवीर्ण सतोखधी मधुनक मुतोखसो मधुमत्पार्थिवग्ं रजः मधुदौरस्तु नः पीता मधुमान्नो वनस्पतिर्मधुमा अस्तु सोर्जः माधुविर्गावो भवन्तो नः पुष्परेणुसमुत्पन्नं सुस्वादुमधुरं मधु तेजः पुष्टिकरं दिव्यं स्नानार्थं प्रतिगृह्यताम् भगवते श्री श्रीसाम्ब सदाशिवाय नमः मधुस्नानं समर्पयामि मधुस्नानान्ते शुद्धोदकस्नानं समर्पयामि शुद्धोदकस्नानान्ते आचनीयं जलं समर्पयामि ॐ अपागुं रसमुद्वयस गुं सौर्जे सन्तगुं समाहितम् अपागुङ्सस्य जो रसस्तम्भो गृहणाम्युत्तममुपयामगृहीतौ सेन्द्राय त्वा जुष्टं गृहणाम्येखते जो निरिन्द्राय त्वा जुष्टतमम् इक्षुसारसमुद्भूतां शर्करां पुष्टिदां शुभां मलापहारिकां दिव्याम् स्नानार्थं प्रतिगृह्यतां भगवते श्रीसाम्ब सदा शिवाय नमः शर्करास्नानं समर्पयामि शर्करास्नानान्ते शुद्धोदकस्नानं समर्पयामि शुद्धोदकस्नानान्ते आचमनीयं जलं समर्पयामि ॐ पञ्चनद्यः सरस्वतीमपि यन्ति स्रोतसः सरस्वती तु पञ्चधासो देशे भवत्सरिता पयोदधिघृतं चैव मधु च शर्करान्वितं पञ्चामृतं मयानीतं स्नानार्थं प्रतिगृह्यताम् भगवते श्री श्रीसाम्ब सदाशिवाय नमः पञ्चामृतस्नानं समर्पयामि पञ्चामृतस्नानान्ते शुद्धोदकस्नानं समर्पयामि शुद्धोदकस्नानान्ते आचमनीयं जलं समर्पयामि ॐ अगुं शोनाते अगुंशोः पृच्यतां परोखा परोः गन्धस्ते सोममवतो मदाय रसो अच्युताः मलयाचलसम्भोत चन्दनेन विमिश्रितम् इदं गन्धोदकस्नानं कुङ्कुमाक्तं नु गृह्यतां भगवते श्रीसाम्ब शिवाय नमः गन्धोदकस्नानं समर्पयामि गन्धोदकस्नानान्ते आचमनीयम् जलम् समर्पयामि ॐ शुद्धवालः सर्वशुद्धवालो मणिवालस्त आश्विनाः श्वेतः श्वेताक्षोरुणस्ते रुद्राय पशुपताय कर्णाजामा अवलिप्ता रौद्रा रूपाः पार्जन्याः शुद्धम यद्यम गंगा जल सृतर्त मैं भक्त शुद्धस्नाय भगवते श्री सांब शिवाय नम शुद्धोदक स्ना सपयाम शुद्धोदकस्ना आचमनीय जलम समर्पयामि ॐ नमस्ते रुद्रमन्यव खवे नमः बाहुभ्यामुतते नमः जाते रुद्रशिवा तनोरघोरापापकाशिनि तया नस्तन्वा शन्तमया गिरिशन्ताभिचाकशीः जामि हस्ते बिभर्षस्तवे शिवाङ्गिरित्रतां कुरुम हि गुं सीः पुरुखं जगत शिवे न वच सात्त्वा गिरिशाच्छा वदामसि जथा नः सर्वमिज्जगद सोमना असत प्रथमो अहिश्च सर्वाञ्जम्भयन् सर्वाश्च जातो धान्यो धराचेः परासु वा असौजस्ताम्रो अरुण उत बभ्रः सोमङ्गलः जे च रुद्रा अभितो दिक्षुश्रिताः सहस्रशो वैखा इमहि असौजो वसर्पति नीलग्रेव विलोहितः उतैनङ्गोपा अदृश्रन्नदृश्रन्नोदहार्जः सदृष्टो मृडयाति नः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मेढुखे अथो जे अस्य सत्त्वानो हेभ्यो कर नम प्रमंधन्वनस्तमुभ राोर्जा